भोकण्डं वारणाण्डं परवरविरटं ढम्पढम्पोरुडम्पम् ढिं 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 ढिढिम्बं दहमपि हवमैर्झुम्पझुम्पैश्च जुम्पैः धुल्यास्तुल्यास्तु तुल्यादुमदुमदुमकै कुन्कुमान्कैकुमान्कैः ये तत्ते पूर्णयुक्तम् अहरः करः पातु मां नारसिंहः भूभृद्भुजङ्गं प्रलयरवरवं प्रज्वलज्वालमालम् खर्जर्जं खर्जदुर्जं ककचकचकचित्खर्जदुर्जर्जयन्तम् भूभागं भोगभागं गगगगगगनं गर्दमृत्योग्रगण्डम् स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः येनाग्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमाम्बोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खगट खगटवो भोजजानुः सुरेन्द्रो निष्कृत्यो हंसराजा गह गह गहतः पातु मां नारसिंहः शङ्खं चक्रं च चापं परशुमशमिषं शूलपाशाङ्कुशास्त्रम् बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः पादद्वन्द्वं धरित्रीकटिविपुलतरो मेरुमध्योड्वमूरुम् नाभिब्रह्माण्डसिन्धुहृदयमपि भवो भूतविद्वत्समेतः दुश्चक्रान्कं स्वबाहुं कुलिशनकमुखं चन्द्रसूर्याग्निनेत्रम् वक्त्रं वह्ने सुविद्युत्सुरगणविजयः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमतनं बद्धकेयूरहारम् रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशाधार्धबाहुम् वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः हे खे नृसिंहाष्टके नरवरसदृशं देववीत्वं गृहीत्वा हे वन्द्यो विप्रदन्दं प्रतिवचनपयायां जनप्रत्यनैषीः शापं चापं खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्ये दैत्येनादं प्रकच विविदुषां पातु मां नारसिंहः झुं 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 झुंकारं जुष जुष जुषितं जानुदेशं जुकारम् हुं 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 हुकारं हरितकहसायन्दिशेपं वकारम् वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षम् लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः भूतप्रेतपिशाच यक्षगणशद्देशान्तरोच्चाटना घोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयम् सन्ध्याकालजपन्तमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरोवरस्तु जयिता सत्पूजिताम्बूतये इति श्रीविजयेन्द्रयति कृतम्
श्रीनृसिंहाष्टकम् सम्पूर्णम्। भोकण्डं वारणाण्डं परपरविरटं ढम्पढम्पोरुडम्पम् ढिं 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 ढिढिम्बं दहमपि हवमैर्झुम्पझुम्पैश्च जुम्पैः धुल्यास्तुल्यास्तु तुल्यादुमदुमदुमकै कुन्कुमान्कैकुमान्कैः एतत्ते पूर्णयुक्तम् अहरः करः पातु मां नारसिंहः। भूभृद्भुजङ्गं प्रलयरवरवं प्रज्वलज्वालमालम् खर्जर्जं खर्जदुर्जं ककचकचकचित्खर्जदुर्जर्जयन्तम् भूभागं भोगभागं गगगगगगनं गर्दमृत्योग्रगण्डम् स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः। येनाग्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमाम्बोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खगटखगटवो भोजजानुः सुरेन्द्रो निष्कृत्योऽहं स राजा गह गह गहतः पातु मां नारसिंहः। शङ्खं चक्रं च चापं परशुमशमिषं शूलपाशाङ्कुशास्त्रम् बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः। पादद्वन्द्वं धरित्रीकटिविपुलतरो मेरुमध्योड्वमूरुम् नाभिब्रह्माण्डसिन्धुहृदयमपि भवो भूतविद्वत्समेतः दुश्चक्रान्कं स्वबाहुं कुलिशनकमुखं चन्द्रसूर्याग्निनेत्रम् वक्त्रं वह्ने सुविद्युत्सुरगणविजयः पातु मां नारसिंहः। नासाग्रं पीनगण्डं परबलमतनं बद्धकेयूरहारम् रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशाधार्धबाहुम् वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। हे खे नृसिंहाष्टके नरवरसदृशं देववीत्वं गृहीत्वा धेपन्द्यो विप्रदन्दं प्रतिवचनपयायां जनप्रत्यनैषीः शापं चापं खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्ये दैत्येनादं प्रकच विविदुषां पातु मां नारसिंहः। झुं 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 झुंकारं जुष जुष जुषितं जानुदेशं जुकारम् हुं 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 हुकारं हरितकहसायन्दिशेपं वकारम् वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षम् लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः। भूतप्रेतपिशाच यक्षगणषद्देशान्तरोच्चाटना झोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयम् सन्ध्याकालजपन्तमष्टकमिदं सद्भक्तिपूर्वादिभिः
प्रह्लादेव बरोबरस्तु जयिता सत्पूजिताम्बूतये इति श्रीविजयेन्द्रयति कृतम् श्रीनृसिंहाष्टकम् सम्पूर्णम्। भोकण्डं वारणाण्डं परपरविरटं ढम्पढम्पोरुडम्पम् ढिं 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 ढिढिम्बं दहमपि हवमैर्झुम्पझुम्पैश्च झुम्पैः धुल्यास्तुल्यास्तु तुल्यादुमदुमदुमकै कुन्कुमान् कैकुमान्कैः एतत्ते पूर्णयुक्तम् अहरहकरः पातु मां नारसिंहः। भूभृद्भुजङ्गं प्रलयरवरवं प्रज्वलज्वालमालम् खर्जर्जं खर्जदुर्जं ककचकचकचित्खर्जदुर्जर्जयन्तम् भूभागं भोगभागं गगगगगगनं गर्दमृत्योग्रगण्डम् स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः। येनाग्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमाम्बोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खगट खगटवो भोजजानुः सुरेन्द्रो निष्कृत्योऽहं स राजा गह गह गहतः पातु मां नारसिंहः। शङ्खं चक्रं च चापं परशुमशमिषं शूलपाशाङ्कुशास्त्रम् बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः। पादद्वन्द्वं धरित्रीकटिविपुलतरो मेरुमध्योड्वमूरुम् नाभिब्रह्माण्डसिन्धुहृदयमपि भवो भूतविद्वत्समेतः दुश्चक्रान्कं स्वबाहुं कुलिशनकमुखं चन्द्रसूर्याग्निनेत्रम् वक्त्रं वह्ने सुविद्युत्सुरगणविजयः पातु मां नारसिंहः। नासाग्रं पीनगण्डं परबलमतनं बद्धकेयूरहारम् रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशाधार्धबाहुम् वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। हे खे नृसिंहाष्टके नरवरसदृशं देववीत्वं गृहीत्वा हे वन्द्यो विप्रदण्डं प्रतिवचनपयायां जनप्रत्यनैषीः शापं चापं खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्येदैत्येनादं प्रकच विविदुषां पातु मां नारसिंहः। झुं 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 झुंकारं जुष जुष जुषितं जानुदेशं जुकारम् हुं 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 हुकारं हरितकहसायन्दिशे बम्बकारम् वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षम् लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः। भूतप्रेतपिशाच यक्षगणशद्देशान्तरोच्चाटना
घोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयम् सन्ध्याकालजपन्तमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरोवरस्तु जयिता सत्पूजिताम्बूतये इति श्रीविजयेन्द्रयतिकृतम् श्रीनृसिंहाष्टकम् सम्पूर्णम्। भोकण्डं वारणाण्डं परवरविरटं ढम्पढम्पोरुडम्पम् ढिं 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 ढिढिम्बं दहमपि हवमैर्झुम्पझुम्पैश्च झुम्पैः धुल्यास्तुल्यास्तु तुल्यादुमदुमदुमकै कुन्कुमान्कैकुमान्कैः एतत्ते पूर्णयुक्तम् अहरहकरः पातु मां नारसिंहः भूभृद्भुजङ्गं प्रलयरवरवं प्रज्वलज्वालमालम् खर्जर्जं खर्जदुर्जं ककचकचकचित्खर्जदुर्जर्जयन्तम् भूभागं भोगभागं गगगगगगनं गर्दमृत्योग्रगण्डम् स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः येनाग्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमाम्बोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खगट खगटवो भोजजानुः सुरेन्द्रो निष्कृत्यो हंसराजा गह गह गहतः पातु मां नारसिंहः शङ्खं चक्रं च चापं परशुमशमिषं शूलपाशाङ्कुशास्त्रम् बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः पादद्वन्द्वं धरित्रीकटिविपुलतरो मेरुमध्योड्वमूरुम् नाभिब्रह्माण्डसिन्धुहृदयमपि भवो भूतविद्वत्समेतः दुश्चक्रान्कं स्वबाहुं कुलिशनकमुखं चन्द्रसूर्याग्निनेत्रम् वक्त्रं वह्ने सुविद्युत्सुरगणविजयः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमतनं बद्धकेयूरहारम् रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशाधार्धबाहुम् वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः हे खे नृसिंहाष्टके नरवरसदृशं देववीत्वं गृहीत्वा धेवन्द्यो विप्रदन्दं प्रतिवचनपयायां जनप्रत्यनैषीः शापं चापं खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्येदैत्येनादं प्रकच विविदुषां पातु मां नारसिंहः झुं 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 झुंकारं जुष जुष जुषितं जानुदेशं जुकारम् हुं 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 हुकारं हरितकहसायन्दिशे बम्बकारम् वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षम्
लं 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 लकारं लघुवण विजय पातु मां नारसिंहः भूत प्रेत पिशाच यक्ष गणशद्देशान्तरोच्चाटना घोरव्याधि महाज्वरं भयहरं शत्रुक्षयं निश्चयम् संध्याकाल जपन्तमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरोवरस्तु जयिता सत्पूजिताम्बूतये इति श्रीविजयेन्द्रयति कृतम् श्रीनृसिंहाष्टकम् सम्पूर्णम्। भोकण्डं वारणाण्डं परवरविरटं ढम्पढम्पोरुडम्पम् ढिं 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 ढिढिम्बं दहमपि हवमैर्झुम्पझुम्पैश्च झुम्पैः तुल्यास्तुल्यास्तु तुल्या दुम दुम दुमकै कुन्कुमान् कैकुमान् कैः ये तत्ते पूर्णयुक्तम् अहरः करः पातु मां नारसिंहः भूभृद्भुजङ्गं प्रलयरवरवं प्रज्वलज्वालमालम् खर्जर्जं खर्जदुर्जं ककचकचकचित् खर्जदुर्जर्जयन्तम् भूभागं भोगभागं गगगगगगनं गर्दमृत्योग्रगण्डम् स्वच्छं पुच्छं स्वगच्छं स्वजनजननुत पातु मां नारसिंहः येनाग्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमाम्बोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खगट खगटवो भोजजानुः सुरेन्द्रो निष्कृत्यो हंसराजा गह गह गहतः पातु मां नारसिंहः शङ्खं चक्रं च चापं परशुमशमिषं शूलपाशाङ्कुशास्त्रम् बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् वन्दे प्रत्येकरूपं परपदनिवस पातु मां नारसिंहः पादद्वन्द्वं धरित्रीकटिविपुलतरो मेरुमध्योड्वमूरुम् नाभिब्रह्माण्डसिन्धुहृदयमपि भवो भूतविद्वत्समेतः दुश्चक्रान्कं स्वबाहुं कुलिशनकमुखं चन्द्रसूर्याग्निनेत्रम् वक्त्रं वह्ने सुविद्युत्सुरगणविजय पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमतनं बद्धकेयूरहारम् रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशाधार्धबाहुम् वन्दे भीमाट्टहासं त्रिभुवनविजय पातु मां नारसिंहः हे खे नृसिंहाष्टके नरवरसदृशं देववीत्वं गृहीत्वा देवन्द्यो विप्रदन्तं प्रतिवचनपयायां जनप्रत्यनैषीः शापं चापं खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्येदैत्येनादं प्रकच विविदुषां पातु मां नारसिंहः झुं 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 झुंकारं जुष जुष जुषितं जानुदेशं जुकारम्
हुं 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 हुकारं हरितकहसायन्दिशे बम्बकारम् वं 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 बम्बकारं वदनदलितटं वामपक्षं सुपक्षम् लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः भूतप्रेतपिशाच यक्षगणशद्देशान्तरोच्चाटना घोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयम् सन्ध्याकालजपन्तमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरोवरस्तु जयिता सत्पूजिताम्बूतये इति श्रीविजयेन्द्रयति कृतं श्रीनृसिंहाष्टकम् सम्पूर्णम्।